इस कार्यक्रम के पुण्यार्जक हैं श्री शांतिनाथ दिगंबर जैन महातीशकारी, सुदर्शन उदय तीर्थ क्षेत्र, आवा, जिला टोंक, राजस्थान। आपका सुदर्शन ये छेद जो है, वो छेद की तो माटी का ही अतिशय ऐसा है, वहाँ की भूमि का ऐसा है। और जिस भूमि पर बताते हैं कि यदि भूमि एनर्जिस्ट हो, उस भूमि पर यदि मूर्ति बैठ जाती है, साधु बैठ जाता है और श्रावक भी एक मिनट को खड़ा हो जाता है, तो उसमें इतनी एनर्जी आती है कि वह संसार के छोटे मोटे विघ्नों को तो यूं पलायन कर जाते। माटी पर बैठने मात्र से, उस क्षेत्र पर जाने मात्र से। सुदर्शन देश के चतुर्मास के समय मैंने जगत को कहा था, ये क्षेत्र यहाँ भगवान के दर्शन में तो जो चमत्कार है वो तो बात का, इस क्षेत्र पर कदम रखते ही यदि 2 मिनट खड़े होकर के भी कायस्वर पढ़ोगे तो तुम्हारे लिए ऐसी शक्ति एनर्जी मिल सकती है, बहुत बड़ी टॉनिक का काम करता है। पूरे राजस्थान में सबसे बड़ी प्रतिमा आज के युग के देसी पाषाण की सबसे पहले यदि कोई प्रतिष्ठित हुई है तो सुदर्शन उदय तीर्थ क्षेत्र आमा में पहली बनी थी और उसकी पहली प्रतिष्ठा हुई। अब तो उससे बड़ी बड़ी भी बन गई हैं, लेकिन सबसे पहली मूर्ति वो बनी थी। और जब सबसे पहले बन के आई थी तो आज भी इतनी बड़ी मूर्ति बन सकती है। शिल्पी को बनाने में भी बहुत बड़ा गर्व बन हुआ। महाराज जी, जयपुर के अंदर पहली बार इतनी बड़ी मूर्ति देसी पाषाण के अंदर बनी और वो पहली मूर्ति थी। और मैंने ये कहा था उस समय विराजमान करते समय मैं वहीं था, ये मूर्ति में इतनी ताकत है कि अब इस मूर्तियां जहां बैठेंगी, एक नहीं सैकड़ों मूर्तियां इससे बड़ी बड़ी भी बैठेंगी। ये चमत्कार इसी मूर्ति का है। आज संसार में जहां जहां बड़ी बड़ी मूर्ति बैठ रही हैं, उस मूर्तियों का मंगलाचरण किया था सुदर्शन उदय तीर्थ क्षेत्र आमा के शांतिनाथ भगवान की मूर्ति ने। मम मम हम सम तम पम झम झम झीम झीम छीम छीम द्राम द्राम द्रीम द्रीम द्रावे द्रावे नमो अर्ते भगवते श्रीमती पवित्र जलीन जिने अभिषेचयामिति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवारिधिरूपकै स्नप्यामि सुजन्माप्तान् जनान् सर्वार्थ सिद्धिदान्। ओम ह्रीं श्री वृषवादि वीरान्ताञ्जलिं स्नप्यामिति स्वाहा। ओम नमः देव्यः, ओम नमः देव्यः। ओम ह्रीं श्रीं क्लीं ऐं अरहं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमो अर्ते भगवते श्रीमते। ओम ह्रीं क्रों मं पापं खण्डय खण्डय जहि जहि दहि दहि पच पच पाचय पाचय। ओम नमो अर्हन् झं झीं छीं हं सं झं भं हाय सः छां झीं छूं छे छै छो छौ छं छः छीं ह्रां ह्रीं ह्रूं ह्रे रै रो रौ रं रा द्रां द्रीं द्रावय द्रावय नमो अर्ते भगवते श्रीमते। ठाठा अस्माकं आज की आषाढ़ कृष्ण अष्टमी दिन शुक्रवार दिनांक 1/2/7/2021 के शांतिधारा कर्ता परिवार डॉक्टर विनय कुमार जी जैन बारावाकी सा परिवार बारावाकी निवासिनः 1 वर्ष के शांतिधारा कर्ता परिवार श्री मोहन कुमार जी वाकुंद्री, कुमारी रेखा जी, निकिता जी, रचिता जी, श्रीमती शोभा नागराज जी सगरी, प्रतिभा सदन कुमार जी, सची देवी, रवि कंडवी, आर्ग्या माहिन आगम, कुमारी मानसी विजयन सह परिवार कोल्हापुर बेंगलोर निवासिनः श्रीमती सुमन जी, स्वर्गीय नरेश जी, खुशबू जी, दामनी जी जैन लोड़ादिया परिवार बांसवाड़ा निवासिनः श्री सुधीर जैन, उर्मिला, अमन हर्ष जैन सह परिवार आरोग्यार्थम मुंबई निवासिनः 1 माह के शांति धारा कर्ता परिवार श्री प्रकाश चंद जी, दमयंती जी, दीपक, रीना, विकास, प्रीति, नमन, वैभव, अवनी, श्रेया जी जैन हरसोरा जयपुर निवासिनः श्री अंजलि पुत्र धर्मवीर जी जैन लखनऊ निवासिनः एवं सकल दिगंबर जैन समाज आवा सकल दिगंबर जैन समाज भारतवर्ष से समस्त जीवानां समस्त शांति धारा कर्ता रहे दृष्टा रहे श्रोता रहे कोरोना महामारी सुरक्षार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्ध्यर्थं सर्वविघ्नवाणार्थं श्रीमद्भगवत् अर्ह सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। श्री शांति भट्टारक पादपद्म प्रसाद सद्धर्म श्री बलायु आरोग्य सुरय वृद्धिरस्तु सद्धर्म स्वशिष्य पर शिष्य वर्ग प्रसिद्धन्तु नः। ओम वृषभादयसि वर्धमान पर्यन्ता चतुर्विंशति अर्हन्तो भगवन्तः सर्वज्ञः परम मंगल नामधेयः यः मुत्रस्य सिद्धिं तन्वन्तु सद्धर्म कार्येषु यः मुत्रस्य सिद्धिं प्रयच्छन्तु नः। ओम नमो अर्ते भगवते श्रीमते श्रीमत् पार्श्वशंकराय श्रीमत् रत्नताय रूपाय दिव्य तेजो मूर्ति प्रभामंडल मंडिताय द्वादश गण सहिताय अन्यचतुष्टय सहिताय समवसरण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोष रहिताय षट्चत्वारिंशत् गुण संयुक्ताय परमेष्टि पवित्राय सम्यक ज्ञानाय स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय। त्रिलोक महिताय अनंत संसार चक्र प्रवर्तनाय अनंत ज्ञान दर्शन वीर सुखास्पदाय त्रिलोक वशंकराय सत्यज्ञान सत्यब्रह्मणे बृहत्फला मंडल मंडिताय ऋषि यारका श्रावक श्राविका प्रमुख चतुः संगोप सर्वनाशनाय घाती कर्म क्षयंकराय अजराय अभवाय अस्माकं सकल दिगंबर जैन समाज आवा सकल दिगंबर जैन समाज भारतवर्ष से समस्त जीवानां समस्त शांति धारा करता रहे समस्त शांति रह दृष्टा रहे श्रोता रहे व्याधिम घिनंतु व्याधिम घिनंतु व्याधिम घिनंतु। श्री जिनाभिषेक पूजन प्रसाद सेवकानां सर्वदोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमो अर्थे भगवते भिक्षुनाशेष दोषकल्मषाय दिव्य तेजो मूर्ति नमः। श्री शांतिनाथाय शांति कराय सर्वविघ्न प्रणाशनाय सर्वरोगाप मृत्यु विनाशनाय सर्व परकृत क्षुद्रोपद्रव विनाशनाय सर्वारिष्ट शांति कराय। ओम भ्राम ह्रीं ह्रौरास यौस नमः। मम सर्वविघ्न शांतिं कुरु कुरु मम सर्वतुष्टिं कुरु कुरु मम सर्वपुष्टिं कुरु कुरु स्वाहा। मम कामं छिन्दि छिन्दि बिन्दि बिन्दि रति कामं छिन्दि छिन्दि बिन्दि बिन्दि बलि कामं छिन्दि छिन्दि बिन्दि बिन्दि क्रोधं पापं वैरं च छिन्दि छिन्दि बिन्दि बिन्दि अग्निवायुभयं छिन्दि छिन्दि बिन्दि बिन्दि सर्वशत्रु विघ्नं छिन्दि छिन्दि बिन्दि बिन्दि सर्वोपसर्गं छिन्दि छिन्दि बिन्दि बिन्दि सर्वविघ्नं छिन्दि छिन्दि बिन्दि बिन्दि सर्वराज्यभयं छिन्दि छिन्दि बिन्दि बिन्दि सर्वचौरदुष्टभयं छिन्दि छिन्दि बिन्दि बिन्दि सर्वसर्ववृश्चिक संघादिभयं छिन्दि छिन्दि बिन्दि बिन्दि सर्वग्रहभयं छिन्दि छिन्दि बिन्दि बिन्दि सर्वदोषं व्याधिं डाम्रं च छिन्दि छिन्दि बिन्दि बिन्दि सर्वपरमन्त्रं छिन्दि छिन्दि बिन्दि बिन्दि सर्वात्मघातं परघातं च छिन्दि छिन्दि बिन्दि बिन्दि सर्वशूलरोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं ज्वररोगं च छिन्दि छिन्दि बिन्दि बिन्दि सर्वनर्मारीं छिन्दि छिन्दि बिन्दि बिन्दि सर्वगजासुगो महेश अजमारीं छिन्दि छिन्दि बिन्दि बिन्दि सर्वस्व धान्य वृक्षलता गुल्मपत्र पुष्पफलमारीं छिन्दि छिन्दि बिन्दि बिन्दि सर्वराष्ट्रमारीं छिन्दि छिन्दि बिन्दि बिन्दि सर्वक्रूर बेताल साकनी डाकनी भयानी छिन्दि छिन्दि बिन्दि बिन्दि सर्ववेदिनियम छिन्दि छिन्दि बिन्दि बिन्दि समस्त शांतिधारा दृष्टारय श्रोतारय कोरोना महामारी सुरक्षार्थम अशुभ कर्म जनित दुखानि छिन्दि छिन्दि बिन्दि बिन्दि अशुभ कर्म जनित दुखानि छिन्दि छिन्दि बिन्दि बिन्दि अशुभ कर्म जनित दुखानि छिन्दि छिन्दि बिन्दि बिन्दि दुष्ट जनकृतान मंत्र तंत्र दृष्टि मुष्टि छल चित्र दोषान छिन्दि छिन्दि बिन्दि बिन्दि सर्वदुष्ट देवदानव बीनर नाहर सिंह योगिनी कृत दोषान छिन्दि छिन्दि बिन्दि बिन्दि सर्वाष्ट कुलीना जनित विष भयानी छिन्दि छिन्दि बिन्दि बिन्दि सर्वस्थावर जंगम वृक्षिक सर्पादि कृत दोषान छिन्दि छिन्दि बिन्दि बिन्दि सर्वसिंहाष्टा पदादि कृत दोषान छिन्दि छिन्दि बिन्दि बिन्दि गोकुलानंदनम च कुरु कुरु सर्वराजानंदनम कुरु कुरु सर्वग्राम नगर खेट करबट मटपत्तम दौड़भुक संवाहानंदनम कुरु कुरु सर्वानंदनम कुरु कुरु स्वाहा। यत्सुखं त्रिषु लोकेषु व्याधिवसन वर्जितम् अभयं क्षेममारोग्यं स्वस्तिरस्तु विधीयते। श्री शांतिरस्तु सदास्तु शिवमस्तु सदास्तु जयोस्तु सदास्तु नित्यमारोग्यमस्तु सदास्तु। अस्माकं सकल दिगंबर जैन समाज आवा सकल दिगंबर जैन समाज भारतवर्षस्य समस्त जीवानां समस्त शांतिधारा कर्ता रहे समस्त शांतिधारा दृष्टा रहे श्रोता रहे तुष्टिरस्तु सदास्तु पुष्टिरस्तु सदास्तु समृद्धिरस्तु सदास्तु कल्याणमस्तु सदास्तु सुखमस्तु सदास्तु अभिवृद्धिरस्तु सदास्तु दीर्घायुरस्तु सदास्तु कुलगोत्र धनानि सदा सन्तु सद्धर्म श्री बलायु आरोग्य सूर्यायु वृद्धिरस्तु सदास्तु। ओम ह्रीं श्रीं क्लीं ऐं रमसियाउसनधिपत्याय मोहरीं ताळं ह्रौं सर्व शान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं रमसियाउसनधिपत्याय मोहरीं ताळं ह्रौं सर्व शान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं रमसियाउसनधिपत्याय मोहरीं ताळं ह्रौं सर्व शान्तिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासं सकल सुख फलधार्यत्वासुनल्पं धीरं वीरं शरीरं निरुपम उपनेता तनोत्वच्च कीर्तिं सिद्धिं वृद्धिं समृद्धिं प्रयथयतु तरणैः स्फुरदुच्चैः प्रतापं कान्तिं शान्तिं समाधिं वितरतु जगतामुत्तमा शान्तिधारा। सम्पूज्यकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञः करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र। बोले देवादिदेव श्री शांतिनाथ भगवान की। मुक्ता फल प्रकर जाल विवृंत शोभम प्रख्यापय स्त्रिजगतः परमेश्वरत्वम्। ओम ह्रीं अष्टप्रातिहर मध्ये छत्रत्रयं स्थापयामः। मुच्चैस्तटं सुरगिरेर्विषात् कौम्भम्। ओम ह्रीं अष्टप्रातिहर मध्ये चम्रद्वयं स्थापयामः। इस कार्यक्रम के पुण्यार्जक थे श्री शांतिनाथ दिगंबर जैन महतीशकारी सुदर्शन उदय तीर्थ क्षेत्र आवा जिला टोंक राजस्थान।